ओम नमो भगवते वासुदेवाय। कुचेलनामा भवतः सतीर्थ्यतां गतस्य सान्दीपनिमन्दिरे द्विज त्वदेकरागेण धनादिनस्पृहो दिनानि निन्ये प्रशमिगृहाश्रमे समानशीलापि तदीयवल्लभा तथैव नो चित्तजयं समेयुषि कदाचिदूचे बत वृत्तिलब्धये रमापतिः किं न सखा निषेव्यते इति रितोऽयं प्रियया क्षुदार्तया जुगुप्समानोऽपि धने मदावहे तदा त्वदालोकनकौतुकाध्ययौ वहन् पठान्ते पृथुकानुपायनम् गतोऽयमाश्चर्यमयीं भवत्पुरीं गृहेषु शैभ्यभवनं समेयिवान् प्रविश्य वैकुण्ठमिवापनिर्वृतिं तवातिसम्भावनया तु किं पुनः प्रपूजितं तं प्रियया च वीजितं करे गृहीत्वा कथया पुराकृतम् यदिन्धनार्थं गुरुदारचोदितैरपत्वर्षत्तदमर्षिकनने त्रपाजिषोऽस्मात्पृथकं बलादथा प्रगृह्यमुष्ठौ सकृदाशिते त्वया कृतं कृतं नन्वियतेति सम्भ्रमाद्रमाखिलोपेत्यकरं रुरोधते भक्तेषु भक्तेन समानितस्त्वया पुरीं वसन्नेकनिशां महासुखं बता परेद्युर्द्रविणं विनाययौ विचित्ररूपस्त्वखल्वनुग्रह यदि ययाचिष्यमदाश्च दच्छितो वदामि भार्यं किमिति व्रजन्नसौ त्वदुक्तिलीलास्मितमग्नदीः पुनः क्रमादपश्यन्मणिदीप्रमालयम् किं मार्गविभ्रंशैति भ्रमन् क्षणं गृहं प्रविष्ट स तदर्श वल्लभां सखी परीतां मणिहेमभूषितां बुबोध चत्करुणां महाद्भुतां सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरोऽमृतं ययौ त्वमेवमापूरितभक्तवाञ्छितो मरुत्पुराधीश हरस्व मे गदान् ॐ श्रीभगवते वासुदेवाय नमः।